नारायणाखिलगुरु भगवन्नमस्ते। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्रीमन्नारायण्यं दशकम् 51 अघासुर निग्रहः वनभोजनं च। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमधीशजे मनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्य विरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरो न्यरुणदघाय वर्तनीं भयानकः सपदिशयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभ प्रसारित प्रथित मुखस्य कानने मुखोदरं विहरन् कौतुकाद्गताः कुमारका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशिथ प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्धमास्थितं महासुर प्रभव महो महत् विनिर्गते त्वयि तु निलीन मञ्जसा नभस्थले न ऋतुरथो जगुत्सुराः सविस्मयै कमलभवादिभिः सुरैः अनुद्धृतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषी स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीमितम्बके निवेशयन् कमलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजित 13 मुदा नुतः सुखाषणं त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् मरुत्पुरी निलय गदात् प्रपाहि माम् मरुत्पुरी निलय गदात् प्रपाहि माम्। नारायणाखिलगुरु भगवन्नमस्ते। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। गुरुवायूरप्पा शरणम्।